सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति। एकदा आचार्यमध्वः भारतस्य उत्तरदेशेषु शिष्यैः सह सञ्चरन् गङ्गानद्याः तटं प्राप्नोत्। तत्र तु न कोऽपि नाविकः दृष्टः। अपरतटे राज्यं शासमानः कश्चन तुरुष्कराजः शत्रुभिया न कमपि मनुजं नदीं तीर्वा आगन्तुम् अन्वमन्यत। शिष्यैः सहितः आचार्यस्तु कथमपि गङ्गां तीर्वा तत्त्वप्रचारं कर्तुमनाः इतस्ततः नावार्थम् अपश्यत्। क्वापि नौका न दृष्टा। आचार्यः किञ्चित् चिन्तयित्वा कटिस्थम् अङ्गवस्त्रं परिगृह्य स्वशिष्यम् आदिदेश, जले अवतीर्यताम् इति। तं शिष्यम् अन्यः तञ्च अन्ये अवलम्बयामासुः। एवं सर्वे आचार्यस्य नेतृत्वे नद्याम् अवतीर्णाः तरणम् अजानन्तः अपि स्वपूर्वपूर्ववर्तिनम् अवलम्ब्य अगाधमपि अपारं गङ्गापारं समीपयामासुः। दूरादेव जले तरतः इमान् दृष्ट्वा तटे स्थिताः राजपुरुषाः राजादेशात् तूर्णमेव अग्रे आगताः एतान् हन्तुकामाः सन्तः। तदा मध्वशिष्यास्तु भीताः किं कर्तव्यतामूढाः च जाताः। आचार्यस्तु अविचलः मञ्जुलया अरबीवाण्या एव तान् अवदत्। अये बलवन्तः भवन्तः किमर्थं जलपतनसाहसे उद्युक्ताः? बहुसङ्ख्याकानां भवताम् अशस्त्रकेभ्यः वेष्टीपूजोपकरणमात्रसहितेभ्यः अस्मत् का वा भीतिः? वयं तु भवतां महाराजेन मेलितुम् आगताः स्मः इति। अनया रसवत्या वाण्या स्वभावतो व्यग्राः अपि एते सैनिकाः एतान् स्वराजसमीपं नीतवन्तः। एतेषाम् आगमनेन आश्चर्यान्वितः राजा आचार्यम् अपृच्छत्, हे नरोत्तम, कथं वा भवन्तः यमभटसदृशान् मत्सैनिकान् वञ्चयित्वा मत्समीपम् आगतवन्तः? ये अपि अत्र तीरं प्राप्नुवन्ति तान् विना प्रश्नादिकं घ्नन्ति मदनुयायिनः। इदानीं किं वा कार्यं भवतां मत्तः? किमर्थम् आगतं भवद्भिः अत्र इति। आचार्यस्तु मन्दहासेन अवदत्, आवयोः तत्त्वम् एकमेव। भवन्तः सूर्यं भगवन्तं मन्यन्ते, वयमपि सवितृनामकं परमात्मानम् आराधयामः। भवन्तः भगवतः मूर्तिपूजां न मन्यन्ते, वयमपि प्रतिमां भगवन्तं न मन्यामहे, किन्तु प्रतिमास्थं सर्वव्याप्तं परमात्मानमेव आराधयामहे। यतो हि प्रतिमासु अप्रबुद्धानाम् इति ऋषिवचनम्। एतच्च तत्त्वं सर्वत्र प्रसारयितुं वयं निरताः स्मः। एवम् अत्रापि आगताः। तस्य च भगवतः प्रसादादेव भवत्सैनिकैः वयम् अबाधिताः भवन्तम् आप्ताश्च इति। अनेन हितवचनेन पुलकितः तुरुष्कराजः आचार्यं सभाजयामास। तत्रैव स्थित्वा स्वीये समग्रे देशे तत्त्वोपदेशं दातुं च प्रार्थयामास। परं तत्त्वप्रतिपादनमेव परिव्राजकस्य स्वस्य कर्तव्यं मन्यमानः आचार्यः कतिचिद्दिनानि तत्र उषित्वा पुनः देशान्तरम् अगमत्।